हरे श्रीनिवास श्रीवेङ्कटेश्वरस्तोत्रम् हरिः ॐ वेङ्कटेशो वासुदेवप्रद्युं नोमितविक्रमः अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनपद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गो केशवो गरुडध्वजः वराहो वामनश्चैव वा नारायण अदोक्षजः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहसूत्रकारपुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिस्सर्वभूतानां भयहृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरिवासश्रीनिवासश्रियः पतिः अच्युतानन्दगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैक्यदैवतं सर्व समस्तदेव कवचं सर्वदेवशिखामणिः इतीदं कीर्तनीयस्य विष्णोरमिततेजसां त्रिकालेयः पापं तस्य न विद्यते राजद्वारे घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोकेत् तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भक् भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वद दुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावीपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशोऽसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वास्थान् साधयाम्यहम् श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम् हरे श्रीनिवास